भारतात् सुदूरं केनेडा देशस्य वैंकूवर नगरे समायोजितेन सप्तदश विश्व संस्कृत सम्मेलनेन संस्कृतस्य समुन्नता उज्ज्वल पताका इतोपि उत्तङ्गतः उत्तोल्यते देश देशान्तरेषु इति विचिन्त्य नूनं गौरवम् अनुभवामो वयम्। संस्कृताय गौरवास्पदं कीदृगासीत् प्रतित्रिवर्षं समायोज्यमानं विश्व संस्कृत सम्मेलनं क्रमेस्मिन् इत्येतत् विषयं निरूपयति अस्मदीयो विशिष्टो वार्ताहरः प्रकाशपन्तः। कनाडा देशे वैंकूवर स्थिते सुरम्ये ब्रिटिश कोलंबिया विश्वविद्यालये जुलाई मासे नवमतः त्रयोदश तिथिं यावत् संपन्नं सप्तदशं विश्व संस्कृत सम्मेलनं देववाण्याः सौन्दर्यानुरूपमेव निश्शेषा आयोजनस्थली अपि स्वर्गीय प्राकृतिक सौन्दर्य समलंकृतासीत्। उद्घाटन समारोहे मुख्यातिथि पदं विभूषितमासीत् भारतस्य मानव संसाधन विकास मंत्रिणा श्रीमता प्रकाश जावडेकरेण। तेन च समाकारिताः संस्कृतानुरागिणो जनाः संस्कृत माध्यमेन ज्ञान प्रेम्णोः दीप प्रज्वालनाय। Scholars need to pay attention to the ways and means of sustaining, promoting and teaching attractively the very language which has nurtured that knowledge treasure. Unless the language is preserved and popularized as a language by a scholar, unless Sanskrit is used and taught as a vibrant living language by teachers and professors, Sanskrit will be relegated to libraries only. I regularly listen to Doordarshan's Sanskrit Vartavani, because that is also one program which has popularized Sanskrit and as a spoken language. सम्मेलनेस्मिन् देशदेशान्तरेभ्यः षट्शताधिकाः संस्कृतविद्वांसः संस्कृतानुरागिणश्च सहभागिनः अभूवन्। तैश्च संस्कृतोन्नयनविषये संस्कृतप्रचारप्रसारार्थञ्च गहनविचारविमर्शो विहितः। विश्वसंस्कृतसम्मेलने सम्पन्ना शास्त्रचर्चा तथा चैव विविधविषयेषु शोधनिबन्धाः अपि प्रस्तुताः। आंकिकीय प्रविधिः उतवा डिजिटल टेक्नोलॉजी माध्यमेन संस्कृतस्य समृद्धिः किल आसीत् तत्र विशेषः विचारबिन्दुः। सकल विद्वद्भिश्च एतद्विषये स्वीय विचाराः उपस्थापिताः। टेक्स्ट और कोश के संबंध हैं तो आप पढ़ सकते हैं संस्कृत में और क्लिक करके इस शब्द का अर्थ ढूंढ कर सकते हैं। We have a package for learning Sanskrit language skills, which is the vocabulary and level 1 and panchatantra kathas and starters kit. For grammar we have beautifully designed sandhi and samasa products through games and activities and lot of fun while learning the language. Vishishya sanganakiya sanskrita vibhage asmat samsthanatah cognitive NLP iti vishayam ashritya eye tracking इति यंत्रम आश्रित्य यत् परीक्षणम् अस्माभिः कृतं तस्य विषये कश्चन प्रबन्धः प्रस्तुतः आसीत्। सम्मेलनस्थले संस्कृत पुस्तक प्रदर्शनी अपि आयोजितासीत्। सममेव संस्कृतस्य डिजिटल टूल्स इति आंकिकीय तंत्रांशाः अपि प्रदर्शिताः। कनाडा देशे एतस्मिन् विश्व संस्कृत सम्मेलनम् अभवत् इति ज्ञात्वा बहु आनन्दः। बहुभ्यः देशेभ्यः जनाः आगतवन्तः, चीनदेशीयाः, जापानदेशीयाः, जर्मनदेशतः, सर्वत्र ते संस्कृतं वदन्ति पठन्ति इति ज्ञात्वा बहु सन्तोषः। कनाडा देशे विश्वसंस्कृतसम्मेलने संस्कृतस्य वैश्विकं रूपं दृष्टवान्। सम्मेलनार्थम् आगतैः विविधदेशीयविद्वज्जनैः स्वविचाराः प्रस्तुताः। My name is Peter Pasetach. I'm from Hamburg, Germany. I'm a postdoc, also teaching some Sanskrit, and I've come here to Vancouver to present my paper on the Haravijaya of Ratnakara. I'm working on philosophy and on philosophy in Jainism, and I was also very happy to see philosophy in Mimamsa and yes, in Samkhya and other fields. So that was a great event too, in my sense. अवसरेस्मिन् अन्ताराष्ट्रिय संस्कृताध्ययन समवायस्य अध्यक्षः प्रोफेसर कुटुम्ब शास्त्री स्वविचारान् अभिव्यक्तवान्। यथानुभूतं मया भारतात्
भारतेतर देशेभ्योपि अनेके युवसंस्कृत विद्वांसः भिन्न भिन्न विषयेषु स्वकीय प्रगल्भ विचारान् प्रस्तुवानाः अस्माभिः उपलक्षिताः। सम्मेलनेस्मिन् कवि समवायोपि एकः विशेषेण समायोजितः, तत्र च बहुविध भावरसा प्लाविताः काव्यकृतयः प्रस्तुताः। विमाने वीक्ष श्वेताभ्रं मनो मे मोदते नित्यं पयोदम् पयोदम् प्राप्य पार्श्वे खे जनोयम् प्रियते गगने। शब्दादि शास्त्र विश्रेष्ठम् हृदये प्रणमाम्यहम्। कवि समवायेस्मिन् वरिष्ठ कविगणैः सममेव युव कविभिरपि स्वीय कविताभिः संस्कृतानुरागिणः अनुरञ्जिताः। शिष्या श्रद्धालवः सप्त संति अरिष्टस्य मद्गुरोः। शिष्या श्रद्धालवः सप्त संत्यरिष्टस्य मद्गुरोः। आसन्दत्रितयं किञ्च भित्तिकानां चतुष्टयम्। संस्कृत कवि समवायेस्मिन् अन्यतम विशेषता आसीत् उर्दू गजल गीतेः संस्कृतानुवादः। अयं च प्रस्तुतः आसीत् प्रोफेसर अशोक अकलूजकर वर्येण। मैं डर रहा हूं तुम्हारी नशीली आंखों से, न लूट ले ये किसी रोज कुछ पिला के मुझे, भीतोस्मि वामे तवलोचनाभ्याम मध्वा प्रताभ्याम बहुदूरगाभ्याम कदाचित् एदे क्वचन प्रदेशे मा लुण्टतां मां किमपि प्रपाय्य। अस्मिन् हि विश्व संस्कृत सम्मेलने संस्कृतस्य वैश्विक स्वरूपं दृग्गोचरीभूतं, तत्र च यूरोप चीन मध्य एशिया क्षेत्रस्थैः संस्कृतानुरागिभिः एकमञ्चे समवेतुम् अवसरो लब्धः। मम नाम इमिंगशन, मूलतः चीनदेशजः। इदानीं संस्कृतम् अहम् आक्स्फोर्ड् विश्वविद्यालये पठामि। मम क्षेत्रं व्याकरणम्। नमो नमः, मम नाम राधा ब्लेंडरमैन, एवञ्च इदानीम् अहं USA देशतः आगता बोस्टन् नगरात्, किन्तु मूलतः अहम् उज्बेकिस्तान् देशतः अस्मि। अहं वनेसा, अहं कनाडादेशस्य मोन्ट्रियल् नगरात् सप्तदशे विश्वसंस्कृतसम्मेलने भागं स्वीकर्तुम् आगतवती। आगामी विश्व संस्कृत सम्मेलनम् 21-2000 वर्षे ऑस्ट्रेलिया देशे कैनबरा नगरे संपत्स्यते। अस्याः आयोजन समितेः अध्यक्षः आशास्तवान् यत् तत् सम्मेलनमपि संस्कृतस्य महायात्रायै अभिनवायाम रूपं सेत्स्यति। My name is McComas Taylor. I teach Sanskrit at the Australian National University. एकविंशति अधिक द्विसहस्र वर्षे जनवरी मासे अष्टादशम विश्व संस्कृत सम्मेलनम् ऑस्ट्रेलिया देशस्य राजधान्यां कैनबरा नगरे भविष्यति। ऐषमः विश्व संस्कृत सम्मेलने सांस्कृतिक कार्यक्रमाणामपि उल्लासः परिलक्षितः। अहमदाबादतः समागतैः संस्कृतोपासकैः नयनाभिरामं गरबा नृत्यं प्रस्तुतम्। अत्र विविध विषयेषु गूढचर्चा, IT विषये, कम्प्यूटेशनल लिंग्विस्टिक्स विषये चर्चा जाता। विश्वव्यापिनी स्वरूपेस्मिन् इयमस्मदीया संस्कृतगंगा निखिलमपि विश्वं ज्ञानप्रेमपूर्ण संस्कारैः संपोषयन्ती निरन्तरं प्रक्रमते। वार्तावल्यै प्रकाशपन्तकृतवृत्तेन सह अहं गवीशद्विवेदी, DD News।